पुकीफलताम्बूलं समर्पयामि। सलालिब्राह्मणमापदेवताभ्यां पुकीफलताम्बूलं समर्पयामि। यजमानस्य समस्त पुकीफलताम्बूलं समर्पयामि। स्मरणदेवताभ्यां पुकीफलताम्बूलं समर्पयामि। तेन सर्वे देवाः सर्वे ब्राह्मणाश्च प्रीयन्तां मम इष्टदेवताभ्यां यजमानस्य इष्टदेवताभ्यां देवताभ्यां ग्रामदेवताभ्यां सामदेवताभ्यां आदित्यादिदेवताभ्यो नमो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। यो देवस्वेतास्माकं देवधर्मादिगोचरे प्रेरित तद्वर्णमुपास्मे विरिञ्चना सौत्पन्ना परमेष्ठिं सर्वजमागरे नुदः सर्वाणि पापानि सर्वस्वस्ति करो भुवा कुशमूले सतो ब्रह्मा कुशमन्दे कुशादशं कुशं कुरु विद्या त्रयो देवाकुशे स्थिताः सर्वमङ्गलमङ्गले शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरीनारायणे वरदमूर्ते वरदमूर्ते श्रीमन्महागणाधिपतये नमो नमः। यजमानस्य इष्टदेवताभ्यां कुलदेवताभ्यां ग्रामदेवताभ्यां सामदेवताभ्यां वासदेवताभ्यां आदित्यदेवताभ्यां सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। मूर्धय परमेश्वरदेवे नमः। अभिगमसो नमोस्ते द्वारप्रणम्य अद्यत्यादि क्रोधिनामस्थानस्य एवं मनुष्याणां विशिष्टायां शुभपुण्यतिथौ आज्ञारूपधर्मशास्त्र पुराणोक्तफलप्राप्त्यर्थं श्रीपरमेश्वर प्रीत्यर्थं मम काश्यप गोत्रे उत्पन्नः प्रदीप दासः यजमानः सपत्नीकः अस्माकं सर्वेषां सहकुटुम्बानां सह भक्तगणानां परिवाराणां द्विपद चतुष्पद सहितानां क्षेम स्थैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थञ्च तथा च मोर्जायि देव्याः परमेश्वर्याः तथा च चल प्रतिष्ठा तथा च होम तथा च मोर्जायि परमेश्वर्याः अखंड कृपा प्रसाद प्राप्ति पूर्वकम् अस्माकं सर्वेषां भक्तगणानां सहपरिवाराणां सर्व क्षेम स्थैर्य विजय अभय आयुः मनोकामना पूर्ति तथा च मोर्जायि परमेश्वर्याः अखंड कृपा प्रसाद तथा च जीर्ण नारिकेल फल विसर्जन नूतन नारिकेल फल आवाहन स्थापन पूजन चल प्रतिष्ठा होमादि सकलं कर्म कामना पाणी सोडा हरे करिष्ये करिष्ये म्हणायचं परत.